विशेष मल्हारी कवच स्तोत्र पाषष्टिविशेषमल्हारिकवचस्तोत्र सनत्कुमारुवाच मुनीनां सप्तकोटीणां वरदं भक्तवत्सलं देवेशं वन्देहं मालसापतीम् अनुग्रहाय देवानाम् मणिरत्नगिरस्पितं प्रसन्नवदनं नित्यं वन्ददेहं मल्लवैरिणं सर्वदेवमयं शान्तं कौमारं करुणाकरम् आदिरुद्रं महारुद्रं वन्ददेहं सात्विकप्रियं भुक्तिमुक्तिप्रदं देवं सर्वाभरणभूषितम् कोटिसूर्यप्रतिकाशं वन्मुदेहं सुरान्तकम् आदिदेवं महादेवं मल्लारी परमेश्वरं वीरसत्त्वं विरूपाक्षं वन्ददेहं भक्तवत्सलं भोगरूपपरं विभूषितं। त्रिशूलादिधरं देवं वन्मुदेहं लोकरक्षकम् इदं पठति यो भक्त्या मल्लारीप्रीतिकारकं भक्तानां वरदं नित्यं प्रणतोऽस्मि महेश्वरं प्रश्रुती वने रणे महादुर्गे राजचोरभयोप्लुते शाकिनी डाकिनी भूत गराक्षसा। गृहपीडासु लोकेषु विषसर्पभयेषु च सदा मल्लारि मल्लारि मल्लारिरिति कर्तनं सप्तजन्म कृतं पापं तत्क्षणादेव नश्यति त्रिकाले तु पठे नित्यं विष्णुलोकं स गच्छति तं प्राप्नोति सर्वलोके महीयते इति श्रीब्रह्माण्डपुराणे चैत्रखण्डे मल्लारिमहात्म्य श्रीमल्लारिकौचं सम्पूर्णम्